ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु शैक्षिकप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 37 पाठः गतपाठः प्रवृत्तः। तस्मिन् 37 पाठे वयं सर्वादौ तावत् वार्तिकं पठितवन्तः। अग्निधिशरणे रणभत्वञ्च इति। तत्र अस्य वार्तिकस्य अर्थः, वार्तिकस्य उदाहरणञ्च अस्माभिः दृष्टम्। अग्निम् इन्धे अग्नीत्, तस्य स्थानम् आग्नेध्रम् इति भवति। अग्नीधशब्दात् रण अपि च अग्नीधशब्दस्य जष्ट्वाभावाय भसंज्ञा भत्वमपि एतेन एव वार्तिकेन उक्तम्। तत्र तात्स्थ्यात् तत्र सः अपि आग्नेध्रः भवति, नाम सः ऋत्विक्। यः अग्नीत् भवति सोऽपि आग्नेध्रः भवति। तात्स्थ्यात् नाम तस्मिन् तिष्ठति इति हेतोः गौणार्थे इत्यपि अस्माभिः पठितं तत्र। ततश्च समिधामाधाने षेण्यण् इति वार्तिकं पठितम्। समिधि इति शब्दात् आधाने इत्यर्थे नाम समिधि इति षष्ठ्यन्तात् समिधाम् आधाने इत्यर्थे षेण्यण् इति प्रत्ययो भवति। षेण्यण् इति प्रत्ययविधानेन सामिधेन्यः मन्त्रः इति रूपं सिद्ध्यति। षेण्यणः षित्करणं तु सामिधेनीरिक् इत्यस्मिन् उदाहरणे नीषः प्रवृत्तिः भवतु इति एतदर्थम्। ततश्च सूत्रं पठितम् अस्माभिः रथाद्यत्। रथशब्दात् यत् प्रत्ययो भवति तस्येदम् इत्यस्मिन् अर्थे इति तस्य सूत्रस्य अर्थः दृष्टः। ततश्च तत्र पत्रपूर्वादञ् इति सूत्रं पठितं। पत्रपूर्वात् रथ इति शब्दात् अञ् इति प्रत्ययः भवति इति अस्माभिः सूत्रस्य अर्थः दृष्टः। ततः च आश्वरथ्यम् इति उदाहरणम्। अश्वरथस्य इदम् यत्न अञ् इति अश्वरथस्य इदम् आश्वरथम् इति रूपं साधितम्। यत् तु गतसूत्रेण, तत्रापि भाष्ये उक्तं वार्तिकम् अपि अस्माभिः स्मृतं। रथाद्रथाङ्गे इति। अस्तु, ततः पत्राद्भर्युपरिषदश्च इति सूत्रं पठितम्। पत्रवाचकात् शब्दात् अध्वर्युशब्दात् परिषत् शब्दात् च तत्र अञ् इति प्रत्ययः भवति। पत्रात् तु बाह्ये अर्थे एव गम्यमाने अञ् प्रत्ययो भवति। अतः अश्वस्य इदं वहनीयम् आश्वम् इति रूपं पठितं। तत्रैव अध्वर्योः इदम् आध्वर्यवम् इति रूपं, परिषदः इदम् इत्यस्मिन् अर्थे पारिषदम् इति च रूपं पठितम्। ततः हलसीराट्ठक् इति सूत्रं पठितम्। हलशब्दात् सीर्शब्दात् च तस्येदम् इत्यस्मिन् अर्थे ठक् इति प्रत्ययो भवति। हालिकं सैरिकम् इति रूपद्वयं साधितम्। ततः
द्वन्द्वाद्वन्द्वैर्मैथुनिकयोः इति सूत्रं पठितं। नाम द्वन्द्वयुक्तात् शब्दात् वैरे अर्थे मैथुनिकार्थे च गम्यमाने वुन् इति प्रत्ययः भवति इति तस्य अर्थः पठितः। तत्र काकोलुकस्य वैरं काकोलूकिका इति भवति। स्त्रीत्वं तु लोकात् भवति इति पठितमेव अस्माभिः। कुत्सकुशिकयोः विवाहः अथवा मैथुनिका नाम विवाहः इत्यर्थः दृष्टः अस्माभिः। कुत्सकुशिकिका इति रूपं भवति। सम्यक्। ततः तत्र वार्तिकं पठितं वैरे देवासुरादिभ्यः प्रतिषेधः इति। वैरार्थः यदि तर्हि देवासुरादिभ्यः तत्र ऊनः प्रतिषेधो वक्तव्यः। तत्र ऊन् न भवति, अणेव भवति, औत्सर्गिकः। देवासुरयोः वैरं दैवासुरम् इति भवति। देवासुरयोः विवाहस्तु दैवासुरिकम् एवं खलु। विवाहपक्षे तु तत्र देवासुरिकम् इति न देवासुरिका इति रूपं भवति। वैरपक्षे एव अयं निषेधः उच्यते इति, अथवा अयं प्रतिषेधः उच्यते इति अर्थः। एवं ततः गतपाठे एतावानेव विशेषः अस्माभिः पठितः। अयञ्च 37 पाठः गतपाठः अस्माकं क्रमे प्रवृत्तः। इदानीं तावत् 37 पाठः प्रकरणस्यास्य तत्र भवत्यारब्धः। तद्धितेषु शैक्षिकप्रकरणस्य 37 पाठः आरब्धो भवति। अस्मिन् पाठे सर्वादौ वयम् इदानीम् अग्रिमं सूत्रं पठन्तः स्मः। तदेवं गोत्रचरणाद्वुञ् इति। गोत्रचरणाद्वुञ् इत्यस्मिन् सूत्रे गोत्रचरणात् इति प्रथमं पदं, वुञ् इति द्वितीयं पदं भवति। गोत्रञ्च चरणश्च, गोत्रचरणं समाहारद्वन्द्वः प्रकृते भवति। तस्मात् गोत्रचरणात् एवं रीत्या भवति। वुञ् इति प्रथमान्तमित्युक्तमेव तस्येदमिति सूत्रम् अनुवर्तते। ततः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा शेषे इति इमानि अपि सर्वाणि सूत्राणि अत्र अनुवर्तन्त एव। समीचीनं। ततः सूत्रस्य अर्थः कर्तव्यः। व्याख्याता किं कथयति इति पश्यामः। गोत्रप्रत्ययान्तात् शाखाध्येतृवाचिनश्च, शाखाध्येतृवाचकः खलु चरणशब्दः इति वयं जातेरस्त्रीविषयादयो पदात् इति सूत्रादारभ्य पठन्तः स्मः। तत्र सन्दर्भे कथयति षष्ठ्यन्तात्, नाम गोत्रप्रत्ययान्तशब्दः षष्ठ्यन्तः अपेक्षितः, शाखाध्येतृवाचकशब्दोऽपि षष्ठ्यन्तः अपेक्षितः। षष्ठ्यन्तात् इदमित्यर्थे, नाम तस्येदमित्यस्मिन् अर्थे तच्छब्देन तर्कः गोत्रशब्दः चरणशब्दश्च गृह्यते। एवं खलु। वुञ् इत्यर्थः, वुञ् इति प्रत्ययो भवति इति। अग्रे कथयति प्रवराध्यायप्रसिद्धमिह गोत्रम् इति अभिप्रेत्योदाहरति इति। एवं खलु। नाम लौकिकमेव अत्र गोत्रं वर्तते। प्रवराध्याये यथा अत्रिः, भृगु, तत्र कौण्डिन्यः, वसिष्ठः इत्यादयः परिगणिताः खलु, तेषामेव लौकिकी गोत्रपरम्परा प्रचलति।
तान् ऋषीन् तेभ्यः ऋषिभ्यः आरभ्य अथ तादृशं प्रसिद्धं गोत्रम् इह विवक्षितं वर्तते इति अभिप्रेत्य उदाहरति किम् औपगवकम् इति। कथं विग्रहः इति चेत् उपगोः इदं गोत्रवाचकात् उपगु इति शब्दः, नाम अत्र अपत्यार्थः सामान्यः गोत्रशब्दस्य इत्यर्थः। अतः गोत्रचरणाद् वुञ् इत्यनेन वुञ् प्रत्ययः, वुञः वु इति अवशिष्यते। उपगु वु आदिवृद्धिः औपगु वु गुणः और्गुणः इत्यनेन औपगो तत्र वु इत्यस्य अकादेशोऽपि कर्तव्यः। औपगो अक, पुनः अवादेशः औपगव आ औपगव औपगव अक मेलनेन औपगवक सुप्रत्ययः अं पूर्वरूपं च विधाय औपगवकम् इति रूपं तत्र सिद्धं भवति। सम्यक्। ततः तदेव व्याख्यात्रापि तदेव उच्यमानमस्ति औपगवस्य इदम् इत्यर्थः। सम्यक्। अग्रे कथयति वस्तुतस्तु औपगवः प्रवरसूत्रेषु न दृष्टः, नाम प्रवरसूत्रेषु अयं न दृश्यते। प्रवरसूत्राणि खलु वर्तन्ते, तस्य प्रवराध्याये एव गोत्रपरम्परा वर्तते। तदेव अत्रिगोत्रं भरद्वाजगोत्रं वसिष्ठगोत्रम् इत्यादिकं खलु वदामः। तस्य अपत्यम् अग्रे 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 सर्वेपि ते तद्गोत्रवाचकाः भवन्ति। अपत्यं पौत्रप्रतिगोत्रम् इति नोच्यते अत्र। एतत् सर्वं वयं आरम्भात् पठन्तः आगताः स्मः एतावत्पर्यन्तम्। अतः नूतनोऽपि अयं विषयः नास्ति, परन्तु अस्य अनुसन्धानम् अयं स्वयं तत्र अनुसन्धाय कथयति व्याख्याता। नाम औपगवः इति प्रवरसूत्रेषु न दृश्यते। न दृश्यते तर्हि कथमत्र औपगव इति शब्दः गृहीतः इति ग्रन्थकारः एव जानीयात्, अथवा अन्यत्रापि अस्य दर्शनं स्यात्। कथयति अग्रे ग्लौचुकायनकं वृत्त्यादौ उदाहृतं, नाम काशिकायां तु ग्लौचुकायनकम् इत्यादि इति नाम इति उदाहरणं तत्र प्रदत्तं वर्तते। तच्च प्रवरसूत्रेषु दृश्यते ग्लुचुकायनि इति नाम तत्र इदम् उदाहरणं दृश्यते। ग्लुचुकायनि इति शब्दात् ग्लौचुकायनि इति शब्दात् मुन् खलु, एवं मुनि सति ग्लौचुकायनकम् इति रूपं सिद्धं भवति। अस्तु, अग्रे इदानीं चरणवाचकात् उक्तं खलु, शाखाध्येतृवाचकात् अथवा शाखाध्येतृवाचिनः षष्ठ्यन्तात् इदमर्थे वुञ् इति। वुन् वुञ् वुञ् इत्यनेन भवति, इत्यनेन सूत्रेण वुञ् इति भवति। तर्हि तत्र चरणविषये कश्चन विशेषः उच्यते। तत्र वार्तिकम् उच्यते, वार्तिकमस्ति। वार्तिकं किं वर्तते? चरणाद्धर्माम्नाययोरिति वक्तव्यम् इत्यस्ति। नाम चरण इति शब्दात् तत्र धर्मार्थे आम्नाये च अर्थे, नाम तत्र वार्तिकस्य पदच्छेदं यदि भवन्तः पश्यन्ति, चरणात् पञ्चम्यन्तं पदं भवति, धर्माम्नाययोः, धर्मश्च आम्नायश्च, धर्माम्नायौ तयोः धर्माम्नाययोः इति सप्तमी विभक्तेः द्विवचनान्तं रूपं भवति। इति अव्ययं भवति। वक्तव्यमिति प्रथमान्तं भवति। तत्र वार्तिकमिदं, वार्तिकेन अर्थः उच्यते। कः वार्तिकस्य अर्थं पश्यामः। व्याख्याता कथयति, पश्यन्तु। चरणाद्यो वुञ् विहितः, सः धर्मे आम्नाये च वाच्ये भवति इति।
नान्यत्र इत्यर्थः। चरणवाचकात् प्रातिपदिकात् तत्र धर्मार्थे आम्नायार्थे एव च, आम्नाय नाम तद् वेदः, वेदाभ्यासो वा, वेदार्थे एव गम्यमाने उञ् इति प्रत्ययो भवति इति अत्र अर्थनिर्णये कश्चन नियमः क्रियते एतेन वार्तिकेन। सम्यक् तत्र उदाह्रियते काठकम् इति। तत्र कथयति पश्यन्तु, कठेन प्रोक्तम् अधीयते कठाः, एवं खलु। कठेन प्रोक्तम् इत्यस्मिन् अर्थे तत्र प्रत्ययो भवति, तस्य प्रोक्ताल्लुकितने लुक् भवति, एवं खलु। कठ इत्येव विशिष्यते, जसि सति कठाः इति भवति। अग्रे कथयति तेषां धर्मः आम्नायो वा इत्यर्थः। कस्य? कठशब्दस्य। नैव, अस्मिन् अर्थे कठशब्दात् कः प्रत्ययः? गोत्रचरणाद् वुञ्, शाकाध्येतृवाचकः खलु कठशब्दः, अतः वुञ् इति प्रत्ययः भवति। कठ वुञ् आदिवृद्धिः, काठ अक, उञः अकादेशोऽपि कर्तव्यः, काठ अक, पुनः यस्य चित्तेन ढकारोत्तरवर्तिनः अकारस्य लोपः, काठक, सु अं पूर्वरूपादिकं विधाय काठकम् इति रूपं तत्र भवति सिद्धम्। आम्नायो वेदाभ्यासः इति कथयति। आम्नायः वेदाभ्यासः इति भवति। सम्यक्। एतावान् विशेषः प्रकृतसूत्रे प्रकृते च वार्तिके भवति। इदानीं वयम् अग्रिमं सूत्रं प्रति गच्छामः। अग्रिमं सूत्रं वर्तते एवं। किं कथयति? सत्यं, सङ्घाङ्कलक्षणे ष्वञ्ञामण्, सङ्घाङ्कलक्षणे ष्वञ्ञामण् इत्येवं रीत्या किञ्चित् वैचित्र्यं सूत्रस्य उच्चारणे भवति, तथापि वर्णान् सम्यक्तया अभ्यस्य उच्चारयितुं शक्नुमः। भवतु। तत्र सूत्रस्य पदच्छेदः द्रष्टव्यः। सूत्रे प्रथमं पदं वर्तते सङ्घाङ्कलक्षणेषु इति। सप्तमी विभक्तेः बहुवचनान्तम् इदं पदं भवति। अञ्यञ्ञाम् इति षष्ठीविभक्तेः बहुवचनान्तं रूपं भवति। अण, अण इति प्रथमान्तं पदं भवति। तत्र प्रथमस्य पदस्य विग्रहं कुर्मः। सङ्घश्च अङ्कश्च लक्षणञ्च, सङ्घाङ्कलक्षणानि, तेषां सङ्घाङ्कलक्षणानि तेषु, सङ्घाङ्कलक्षणानि तेषु सङ्घाङ्कलक्षणेषु इति खलु प्रथमं पदं वर्तते। ततः द्वितीयस्य पदस्य विग्रहं कुर्मः। ऐञ्च ञञ्च इञ्च, ऐञ्यञ्यः, तेषाम् ऐञ्यञ्याम्, एवं रीत्या तत्र बहुत्वं प्रयोक्तव्यम्। विग्रहः अत्र कर्तव्यः। इतरेतरयोगद्वन्द्वः अस्मिन् पदे भवति। गोत्रचरणात् वुञ् इत्यस्मात् सूत्रात् गोत्रात् इत्यनुवर्तते। तस्येदं प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा शेषे, एते सर्वेपि अधिकाराः अत्र लभ्यन्ते। समीचीनं। ततः प्रकृते
सूत्रार्थः कर्तव्यः वर्तते। किं कथयति व्याख्याता पश्यन्तु। अयन्तात् ययन्तात् इयन्तात् च सङ्घे अङ्के लक्षणे च इदन्त्वेन विवक्षिते अनित्यर्थः च स्यापवादः। नाम च प्रत्ययं प्रबाध्य अयमण भवति इति। नाम एतेन सूत्रेण अण यदि विधेयः तर्हि तस्मै अणे अथवा तदणविधानाय अयन्तं वा भवेत् तत्प्रातिपदिकम् अथवा ज्ञयन्तं भवेत् अपि च अथवा च इयन्तं भवेत्। अयन्तानि ययन्तानि इयन्तानि च प्रातिपदिकानि अस्माभिः पूर्वं पठितानि सन्ति। अपि च तत्र सङ्घार्थे अङ्गार्थे लक्षणार्थे च गम्यमाने इत्यपि उक्तं खलु। एवं खलु। तत्र अयं तु सूत्रार्थः। अत्र कश्चन विशेषः वार्तिककृतापि उच्यते। अतः वार्तिकं पश्यामः। वार्तिकमस्ति घोषग्रहणमपि कर्तव्यम् इत्यस्ति। कथयति सङ्घाङ्कलक्षणघोषेषु इति कर्तव्यम् इत्यर्थः। सङ्घाङ्कलक्षणेषु इति खलु सूत्रं कृतं, न तत्र घोष इत्यपि पठनीयं। ततः सङ्घाङ्कलक्षणघोषेषु इति वक्तव्यम् इति सूत्रं कर्तव्यम् इत्यर्थः। ततः कथयति तथा च तिस्रः प्रकृतयः प्रत्ययाश्चत्वारः इति न यथासङ्ख्यम्। एवं खलु। तथा वा अथवा त्रयः प्रत्ययाः प्रकृतयः नैव प्रत्ययाः चत्वारः नैव। प्रत्ययाः कति परिगणिताः? ऐञ्च ञञ्च इञ्च त्रयः खलु प्रत्ययाः पठिताः। प्रत्ययः भिन्नः अर्थः प्रत्ययार्थः भिन्नः भवति। एवं खलु। सम्यक्। प्रत्ययार्थः कति उक्ताः अधुना? सङ्घार्थः, अङ्गार्थः, लक्षणार्थः, घोषार्थः, एवमेव चत्वारः प्रत्ययार्थाः उक्ताः। एवं खलु। प्रत्ययस्तु अत्र ऐ एव विधेयः वर्तते। ऐन अण एवं खलु। अणेव विधेयः वर्तते। एवं खलु। परन्तु किं प्रत्ययान्तेभ्यः अयम् अण विधेयः इति चेत् अयन्तात् ञयन्तात् इयन्तात् च ते तु त्रयः एव वर्तन्ते। प्रकृतयः अपि त्रयः एव तर्हि भवन्ति अत्र। एवं खलु। ऐ प्रत्ययान्ता प्रकृतिः एका, ञै प्रत्ययान्ता एका प्रकृतिः, इय प्रत्ययान्ता च काचित् प्रकृतिः। आहत्य तिस्रः प्रकृतयः अत्र भविष्यन्ति। अर्थाः अधुना चत्वारः उपस्थिताः वर्तन्ते। घोषग्रहणमपि कर्तव्यम् इति वार्तिकबलात् इति भेदः अस्ति। अत एव उक्तवान् तिस्रः प्रकृतयः प्रत्ययाश्चत्वारः इति न यथासङ्ख्यम्। अतः अधुना अत्र यथासङ्ख्यनियमः न भवितुम् अर्हति वार्तिकारम्भद्वारा। वार्तिकारम्भं यदि कुर्मः तर्हि यथासङ्ख्यनियमस्य प्रकृते प्रसक्तिः न सम्भवति। कुतः? प्रत्ययार्थास्तु चत्वारः वर्तन्ते, प्रकृतयस्तु तिस्रः एव। अयन्तप्रकृतिः, ययन्तप्रकृतिः, इयन्तप्रकृतिश्च। एवं खलु। अतः न यथासङ्ख्यं, नाम यथासङ्ख्यनियमः अत्र नैव प्रवर्तते इति। तर्हि इदानीम् उदाहरणानि द्रष्टव्यानि। अयन्तात् अणः उदाहरणमुच्यते। तत्र प्रथमं पश्यन्तु उदाहरणमस्ति बैदः। आदौ उक्तवान् ऐ, नाम ऐ प्रकृत्या अथवा अयन्तप्रकृत्या अणः उदाहरणम् इदं वर्तते इति अर्थः।
तत्र कथं विग्रहः इति चेत् अग्रे अग्रे कथ्यते सङ्घो अङ्को घोषो वा सङ्घाङ्कलक्षण एवं तत्र लक्षणम् अपि अग्रे उक्तम्। एवं खलु तर्हि विग्रहः कथं वैदः सङ्घोऽङ्को लक्षणो वा वैदं लक्षणम् एवं खलु विदानां सङ्घः विदानाम् अङ्कः विदानां लक्षणं विदानां घोषः एवं रीत्या प्रकृते विग्रहः कर्तुं शक्यते। कुतः यथा तथा अत्र अर्थानुरोधः वर्तते तथा अत्र अर्थः अपेक्षितः अस्ति इति एतदर्थम्। एवं खलु तर्हि प्रकृते तत्र वैदम् इति उदाह्रियते। वैद यः शब्दः सः अञन्तः वर्तते वा न वा तदेव तत्र अनृष्यानन्तर्ये विदादिभ्यो इत्यनेन सूत्रेण अञ् प्रत्ययः क्रियते विद अञ् ततः तत्र वैद इति शब्दः सिद्धः भवति। एवं खलु एकवचने वैदः द्विवचने वैदः बहुवचने तु तद्राजस्य बहुश्रुतेनैवास्त्रियाम् इति लुक् भवति। एवं किल सः नाम विद इत्येव शब्दः तत्र अवशिष्यते तर्हि बहुवचने विदाः इत्युच्यते इति भवति सम्यक्। तर्हि तत्र तद् विदानां सङ्घः विदानाम् अङ्कः विदानां लक्षणं विदानां घोषः इति विग्रहे विवक्षिते तत्र विद इति षष्ठ्यन्तात् सङ्घाङ्कलक्षणेषु ञामण इत्यनेन सूत्रेण अण इति प्रत्ययः भवति। एवं खलु अञन्तात् अण एषः वर्तते इति स्मर्तव्यम्। तर्हि अपि वैद इत्येव खलु लभ्यते मानव अतः पुंसि चेत् तर्हि तत्र वैदः सङ्घः अङ्कः वैदः सङ्घः अङ्कः घोषः इत्यादीनि रूपाणि तत्र अवगन्तव्यानि। एवं खलु आं ततः अग्रे वैदं लक्षणम् अञन्तात् अणः उदाहरणं दृष्टम्। इदानीम् अञन्तात् ञञः उदाहरणं पश्यामः। एवं किल तत्र उक्तं ञञ् गार्ग्यः गार्गम् इति तत्र व्याख्याता कथयति गार्ग इति सङ्घः अङ्कः घोषः वा इति अर्थः नाम गार्गः प्रकृतसङ्घः अस्ति अथवा अङ्कः वा अथवा घोषः वा भवेत् इति। परन्तु ततः पूर्वम् एकम् उदाहरणम् उक्तं खलु वैदं लक्षणम् इति। वैदः सङ्घः अङ्कः घोषो वा सङ्घाङ्कलक्षण आं सङ्घे अङ्के सङ्घाङ्कलक्षण एवं तत्र सङ्घाङ्कलक्षणेषु ञामण नाम सङ्घार्थे अङ्कार्थे तु घोषार्थे च वैदः इति रूपं साधितम् अञन्तम् इति पूर्वं लक्षणार्थे वैदम् इति साधितम्। एवं खलु अयन्तादेव तदपि उदाहरणं भवति लक्षणार्थे अपि वैदम् इति उदाहरणं भवति इति प्रक्रिया पूर्ववत्। ययन्तात् गार्गम् इति अस्ति उदाह्रियमाणं तत्र कथयन् अस्ति व्याख्याता किं पश्यन्तु गार्ग इति सङ्घः अङ्कः घोषो वा इति शेषः गार्गमिति लक्षणम् इति शेषः। एवं खलु नाम गर्गवंशजानां सङ्घः वा अङ्कः वा लक्षणो वा घोषो वा
एवं रीत्या तत्र समन्वयनं तत्र अर्थः ज्ञातव्यः। यतः तस्मिन् तेषु अर्थेषु एव अस्माभिः अत्र प्रत्ययविधानं क्रियमाणं वर्तते। एवं खलु। अग्रे गच्छति। एवं दाक्षो इत्यत्रापि इञः इदम् उदाहरणं वर्तते। इङ् दाक्षः दाक्षम् एवं खलु। लक्षाणां सङ्घः लक्षणः घोषः इत्यादि अर्थः अत्र विवक्षितः। तर्हि दाक्षिशब्दः आदौ खलु साध्यते। दाक्षिशब्दः तु तत्र इकारान्तः भवति खलु। कथम् इयं प्रत्ययः तत्र भवति केन? अत्र इय इत्यनेन वा न वा? तर्हि तत्र इयन्तात् अयं प्रत्ययः अण भवति इत्यर्थः। बहुवचने आगच्छति सः इयं, परन्तु तस्य लुग् भवति। ततः सङ्घाङ्कलक्षणेषु इयामण् इत्यनेन सूत्रेण अणि सति दाक्षः दाक्षम् इति रूपद्वयं भवति। एवमेव तत्र प्रथमा बहुवचने गत उदाहरणे ञयोश्च इत्यनेनापि ञयः अपि लुग् अवगन्तव्यः, लुग् ज्ञेयः। तत्रापि एषैव लुग् अवस्था लुगः व्यवस्था अस्माभिः अवगन्तव्या इति। एवं खलु। ततः किं कथयति व्याख्याता इति पश्यामः। नन्वङ्कलक्षणयोः पर्यायत्वात् पृथग्ग्रहणं व्यर्थम् इत्यतः आह। खलु। अङ्कशब्दः लक्षणशब्दः इत्यनयोः पर्यायत्वं वर्तते। न यः अङ्कशब्दस्य अर्थः वर्तते सः लक्षणशब्दस्यापि भवति, यः लक्षणशब्दस्य अर्थः वर्तते सः अर्थशब्दस्यापि भवति खलु। अङ्कलक्षणयोः पर्यायार्थत्वात् पृथग्ग्रहणं व्यर्थम् इत्यर्थः। न पर्यायत्वात्, पर्यायार्थत्वात् इति न, पर्यायत्वान् अनयोः पर्यायत्वं वर्तते। अतः पृथग्ग्रहणं प्रकृते यत् कृतं वर्तते तद् व्यर्थम् अस्ति इति आक्षेप्यते। इत्यतः परं परमपरेति मूले उक्तं खलु। उक्तं मूले तु परमपरा इति न उक्तं, परम्परा इत्युक्तं। परम्परासम्बन्धः अङ्कः इति तत्र भेदं ज्ञापयन् अस्ति, अर्थगतभेदमपि ज्ञापयन् अस्ति। परम्परासम्बन्धः अङ्कः, परम्परासम्बन्धः अङ्कः भवति। साक्षात् तु लक्षणं, साक्षात् यः सम्बन्धः भवति तत्तु लक्षणम् इत्युच्यते। अयं भेदः वर्तते। यथा गवादिनिष्ठ तप्तमुद्राविशेषः इति उच्यते। गवादिनिष्ठतप्तमुद्राविशेषः नाम गवादिषु तत्र सन्तप्तेन सन्तप्ता उष्णा या मुद्रा भवति तस्याः सम्यक्तया औष्ण्यं तस्याम् उत्पाद्यते। ततः पूर्वं तत्र पशूनां चर्मणि तत् स्थाप्यते। तत् कदापि न च मार्जितं भवति, तस्य मार्जनं न भवति इति, दृढतया तत् तिष्ठति इति। अतः अङ्कशब्दस्य अयम् अर्थः। तस्य हि गोद्वारा स्वामिसम्बन्धः इति। गोद्वारा स्वामिसम्बन्धः नाम गवि सः वर्तते। कः? मुद्राविशेषः। अतः तत्र गोद्वारा स्वामिसम्बन्धविशेषः तत्र अवगन्तव्यः इति। अतः
अङ्कशब्दः लक्षणशब्दः इत्यनयोः द्वयोः अपि अर्थैक्यत्वात् प्रकृतये अस्य परिगणनं न कर्तव्यम् इति तु वक्तुं न शक्यते। एवं खलु? ततः तत्र अग्रे उच्यते साक्षात् तु लक्षणम् इत्युच्यते। विद्याविशेषस्तु देवदत्ते साक्षात् विद्यमानत्वात् तस्य लक्षणम् इत्यर्थः इत्युच्यते। अर्थात् नाम देवदत्ते विद्या वर्तते अथवा विद्याविशेषः वर्तते। साक्षात् विद्यमानत्वात् तस्य लक्षणम् इत्यर्थः। वदामः खलु देवदत्तः विद्यावान्, अतः विद्यावत्त्वं तस्य लक्षणत्वेन परिगण्यते। अयं भेदः वर्तते इति। अङ्कलक्षणयोः मध्ये प्रकृतस्थले, अतः अङ्कद्वारा एव लक्षणार्थः अपि भवति साम्यार्थत्वात् इति तु न भ्रमणीयम्। अर्थभेदोऽपि अस्ति, एवं खलु? अतः तत्र वैदी विद्या इत्युदाह्रियते स्त्रीलिङ्गे। घोषशब्दस्य अर्थं कथयति? घोषः आभीरपल्ली स्यात् इत्यमरः। गोपगृहसमूहः आभीरपल्ली इत्युच्यते इति कोशेषु तत्र द्रष्टव्यम्। तस्य कृते घोष इति शब्दः, सोऽपि अर्थः अत्र ग्राह्यः। सङ्घाङ्कलक्षणे शून्यामण इत्यत्र अतः अर्थेषु घोषशब्दः यः गृहीतः तस्य एवं कोशेषु अपि अर्थविशेषः ग्राह्यः। अत्र च घोष आभीरपल्ली इति उक्तमेव। सम्यक्। तदेव मूले उक्तं खलु, नाम परम्परासम्बन्धः अङ्कः भवति। साक्षात् तु लक्षणं, नाम साक्षात् यः सम्बन्धः परम्परया न, साक्षात् तस्मिन्नेव यद् भासते। वैदी विद्या नाम साक्षात् तं दृष्ट्वा अथवा तस्य व्यवहारम् अथवा तस्य वचनं श्रुत्वा ज्ञायते, आम् एषः तु विद्यमान् अस्ति इति। तल्लक्षणत्वं घोषशब्दस्य च अर्थः दृष्टः एव। सङ्घो नाम समूहः, एते अर्थाः अत्र परिगणिताः वर्तन्ते। एतेषु अर्थेषु अयन्तात् ञयन्तात् इयन्तात् च अणप्रत्ययः येषु उदाहरणेषु दृष्टः, तावदेव। अतः वैदः वैदम् इत्यादीनि उदाहरणानि, स्त्रीलिङ्गे वैदी इति च उदाहरणं तत्र साधितं। दाक्षम् इति च, दाक्षः दाक्षम् इत्यपि साधितम्, एवं खलु? इति तत्र कश्चन विशेषः एतत् सूत्रगतः भवति। सम्यक्। ततः इदानीम् अत्र अग्रे किं कथयति तद् द्रष्टव्यम्। सूत्रं वर्तते, शाकलाद्वा इति। शाकलात् इत्यत्र पञ्चमी विभक्तेः एकवचनं वर्तते। वा इति अव्ययपदं वर्तते, एवं खलु? तत्र सङ्घाङ्कलक्षणेषु यामण् इत्यस्मात् सूत्रात् सङ्घाङ्कलक्षणेषु इति, अपि च यञः सङ्घाङ्कलक्षणेषु यामण् ञञ् ञञ् सङ्घाङ्कलक्षणेषु यामण् इति ञञ् ञञ् इत्यस्यापि अनुवर्तनं वर्तते। पश्यामः, व्याख्याता कथयिष्यति। ततश्च तत्र वार्तिकं खलु पठितं, घोषग्रहणमपि कर्तव्यम्। तस्मात् सूत्रात् वर्तते घोषपदस्यापि अनुवर्तनम् अस्माभिः कर्तव्यम्। ततः प्रकृते
गोत्रचरणाद् वुञ् इत्यस्मात् सूत्रात् गोत्रात् तस्येदम् इति सूत्रं प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद् वा शेषे एतेषामपि अत्र अनुवर्तनं ज्ञेयं। ततः सूत्रार्थं पश्यन्तु किं कथयति। शकलेनेति इति कथयति, परन्तु मूले किमुक्तं? एषः प्रायः उदाहरणविषये चर्चाम् आरब्धवान् व्याख्याता। मूले तु तत्र तावदेव अण्वोक्तेऽर्थे अण् वा उक्ते अर्थे यः अर्थः पूर्वम् उक्तः सङ्घाङ्कलक्षणेषु अपि च घोषे च अर्थे गम्यमाने। शकल इति शब्दात् अण् भवति, विकल्पेन भवति उक्ते अर्थे, नाम यः उक्तः अर्थः पूर्वं वर्तते। पूर्वं कः उक्तः अर्थः वर्तते? पूर्वं वर्तते अयन्तात् इयन्तात्, अयन्तात् इयन्तात् इयन्तात् च तस्येदम् इति इत्यस्मिन् अर्थे अण् प्रत्ययो भवति इति उक्तं वर्तते। तद् अत्र शकलशब्दविषये अपि भवति इति उच्यते। सम्यक्। तत्र तर्हि अण् भवति, तर्हि अण् तु विकल्पेन भवति पक्षे, तर्हि कः प्रत्ययः? तदर्थमुच्यते पक्षे चरणत्वाद् वुञ्, चरणत्वात् वृक्षे वुञ् अपि भवति इति उच्यते। तर्हि उदाहरणानि द्रष्टव्यानि। शकलेन प्रोक्तम् अधीयते शाकलाः इति। तेषां सङ्घः अङ्कः घोषः वा शाकलः शाकलकः, एवं खलु इति उच्यते। तर्हि तत्र किं कथयति अग्रे व्याख्याता, तत् पश्यन्तु। शकलशब्दात् प्रोक्ताणन्तात्, प्रोक्तार्थे यः अण्, तादृश अण् यः वर्तते शकलशब्दस्य अन्ते, शकलशब्दात् प्रोक्ताणन्तात्, प्रोक्तः यः अण् तदन्तात् अध्येतृप्रत्ययस्य लुकि, अध्येतृप्रत्ययः यः वर्तते तस्य लुकि, शाकलशब्दात् गोत्रचरणात् इति धर्माम्नाययोः वुञोपवादः अण् इति, नाम एवं प्रक्रिया अत्र आरब्धा भविष्यति इति, एवं खलु। तर्हि आदौ पुनः पश्यन्तु पङ्क्तिं। शकलशब्दात् प्रोक्तात् अणान्त अध्येतृप्रत्ययस्य लुकि, नाम तत्र तर्हि कथं विग्रहः कर्तव्यः? शकलेन प्रोक्तम् अधीयते शाकलाः, मूले अस्ति खलु शकलेन प्रोक्तम् अधीयते शाकलाः, तेषां सङ्घः अङ्कः घोषः वा शाकलः शाकलकः इति खलु उच्यते। शकलेन प्रोक्तम् अधीयते शाकलाः, तत्र शकलशब्दात् प्रोक्तार्थे तत्र अण् प्रत्ययः, अण् प्रत्यये सति च तत्र शाकल इति रूपं सिद्धं भवति। ततः अध्येतृवेदित्रर्थे यः प्रत्ययः तदधीते तद्वेद, तेन सूत्रेण अण् प्रत्ययः भवति। एवं खलु। तदेव कथयति अध्येतृप्रत्ययस्य लुकि, तस्य अणः लुक् भवति। तथापि शाकलशब्दस्तु सिद्धः खलु। यथा अत्र प्रोक्ताण् विहितः, तदनन्तरम् अध्येतृप्रत्ययस्य लुग् विहितः, तदनन्तरं न तदधीते तद्वेद इत्यस्मिन् अर्थे ततः पश्चात् अत्र अण् कृतः वा न वा। लुकि कथयति शाकलशब्दात् गोत्रचरणात् इति, नाम गोत्रचरणात् धर्माम्नाययोः इति, धर्माम्नाययोः वुञः अपवादः अण्, नाम धर्माम्नाययोः अर्थयोः गम्यमाने प्रकृते एतेन सूत्रेण सङ्घाङ्कलक्षणेषु ञामण् वुञं प्रबाध्य अण् प्रत्ययो भवति। तदभावे वुञ्, नाम तस्य अभावे तु वुञ् एव भवति। तर्हि अणि सति कः किं रूपं? शाकलः इति।
शकल अण पूर्वरूपादिकं विधाय शाकल इति रूपं सिद्धं भवति। तदभावे वुञ् नाम यस्मिन् पक्षे अयम् अण न भवति तस्मिन् पक्षे तु अयं वुञ् भवितुम् अर्हत्येव इति। एवं खलु। अतः अणः पक्षे शाकलः इति रूपं, वुञः पक्षे शाकलकः इति च रूपम् अत्र अस्माभिः बोध्यम्। सम्यक्। ततः तत्र मूले किमपि कथयति इति पश्यामः। शकलेन प्रोक्तम् अधीयते शाकलाः तेषां सङ्घाङ्को घोषः वा शाकलः शाकलकः इति एतावदेव खलु उक्तं वर्तते। लक्षणे क्लीवता इत्युच्यते। नाम लक्षणार्थस्यापि प्रकृते अनुवर्तनम् अस्ति एव खलु। यथा पूर्वं वैदं लक्षणम् इति साधितं तद्वत् प्रकृतेपि क्लीवता, क्लीवतार्थः नपुंसकता नाम नपुंसकलिङ्गमेव भविष्यति। लिङ्गञ्च लोकात् कोशाद्वा। अस्तु, तर्हि प्रकृते शाकलकम् अथवा शाकलम् इति लक्षणार्थे रूपं साधनीयं। शाकलं लक्षणं शाकलकं लक्षणम् इति वा तत्र वक्तव्यम् इति कश्चन विशेषः अस्मिन् सूत्रे उक्तः। शाकलाद्वा इत्यत्र। अतः लक्षणे क्लीवता इत्यस्यापि एवम् अभिप्रायः ज्ञातव्यः। नाम अत्र नपुंसकलिङ्गत्वम् अपेक्षितम् अस्ति इति। एवं खलु। ततः अग्रिमं सूत्रम् अत्र पठ्यते, अग्रिमं सूत्रं पठनीयं वर्तते। तच्च सूत्रं भवति एवं। पुनः वदामि। छन्दोगौक्थिकयाज्ञिकबहुव्रतनटाञ्यः। पुनः पठ्यते। छन्दोगौक्थिकयाज्ञिकबहुव्रतनटाञ्यः। एवं रीत्या प्रकृते सूत्रस्य पदच्छेदः द्रष्टव्यः। गतसूत्रस्य तु सर्वोऽपि विषयः अस्माभिः स्पृष्ट एव इति भावयामि। प्रकृते छन्दोगौक्थिकयाज्ञिकबहुव्रतनटात् इति एकं पदम् अस्ति। पञ्चम्यन्तं, पञ्चमीविभक्तेः एकवचनान्तम् इदं पदं भवति। ततश्च ञः इति द्वितीयं पदं भवति, प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं च भवति। विग्रहः अत्र एवं वक्तव्यः। छन्दोगश्च औक्थिकश्च याज्ञिकश्च बहुवृचश्च नटश्च। छन्दोगौक्थिकयाज्ञिकबहुव्रतनटन्। तस्मात् छन्दोगौक्थिकयाज्ञिकबहुव्रतनटात् इति पञ्चमीविभक्तेः एकवचनम् अत्र ज्ञेयम्। ञः इति पदान्तरं भवति। ञः इति प्रथमाविभक्तेः एकवचनान्तम् अस्त्येव। प्रकृतसूत्रं प्रति तस्येदं प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा शेषे एते सर्वेपि अनुवर्तन्ते अथवा एते अधिकाराः अत्र लभ्यन्ते। एवं खलु। ततश्च व्याख्याता किं कथयति तत् पश्यामः। सूत्रार्थाय एव अग्रे आरब्धवान् अस्ति पङ्क्तिं।
कथयति सङ्घादयो निवृत्ताः सङ्घाङ्कलक्षण इत्यादयः ये अर्थाः उक्ताः तेषाम् अर्थानां तु निवृत्तिः जाता। अग्रे कथयति तदेव घोषग्रहणमपि कर्तव्यं तदपि निवृत्तम्। अग्रे उक्तम् अग्रे उच्यमानं वर्तते छन्दोगादीनां चरणत्वात् धर्माम्नाययोः इति सम्बध्यते। पूर्वं वार्तिकं पठितं खलु चरणात् धर्माम्नाययोरिति वक्तव्यम्। अतः तस्य वार्तिकस्य प्रकृते सम्बन्धो वर्तते इति अर्थः। एवं किल। ततः सूत्रार्थमुच्यते छन्दोग औक्थिक याज्ञिक बह्वृच नट एभ्यः धर्मे आम्नाये च आम्नायः नाम वेदाभ्यासः इति पूर्वमुक्तमेव आम्नाये च इदन्त्वेन विवक्षिते ञः स्यादित्यर्थः। तत्र धर्मे आम्नाये च अर्थे गम्यमाने इदन्त्वेन नाम छन्दोगस्य इदम् औक्तिकस्य इदम् अथवा छन्दोगानाम् इदम् इत्याद्यर्थे अग्रे वक्ष्यन्ते उदाहरणान्यपि। एवं खलु इति तु सूत्रस्य अर्थः। इदानीम् अग्रे किमपि उच्यमानं वर्तते व्याख्यात्रा सः किं कथयन्नस्ति तत् पश्यामः। ननु नटस्य अचरणत्वात् तत्र धर्माम्नाययोः कथम् अन्वयः इत्याशङ्कते। एवं खलु। परन्तु ततः पूर्वं यानि उदाहरणानि साधितानि वर्तन्ते तानि उदाहरणानि अपि अस्माभिः द्रष्टव्यानि तेषां रूपसिद्धिः च कर्तव्या। ननु इत्यतः अग्रे वयं द्रक्ष्यामः नाम व्याख्यायां। तत्र प्रथमम् उदाहरणं दत्तं छन्दोगानां धर्मः आम्नायो वा छान्दोग्यम्। एवं किल। छन्दोग आम् इति षष्ठ्यन्तात् तत्र ञ इति प्रत्ययो भवति तस्य य अवशिष्यते छन्दोग य सः ञित् इति कृत्वा आदिवृद्धिः छान्दोग य ततः गकारोत्तरवर्तिनः अकारस्य लोपः छान्दोग य छान्दोग्य। एवं खलु। सु अं पूर्वरूपादिकं विधाय छान्दोग्यम् इति रूपं सिद्धं भवति। ततः परं द्वितीयः शब्दः औक्थिक इति पठितः सूत्रे तस्य उदाहरणं प्रस्तूयते किमिति चेत् तत्र तस्य विग्रहः कर्तव्यः। विग्रहः कथमुच्यते चेत् औक्थिकानां धर्मः आम्नायः वा इति। इत्येवं रीत्या अत्र विग्रहः वक्तव्यः। सम्यक्। तत्र औक्थिक इति षष्ठ्यन्तात् छन्दोग औक्थिक याज्ञिक बहुवचनान्यः इत्यनेन सूत्रेण ञ इति प्रत्ययः य इति अवशिष्यते। एवं खलु। पर्जन्यवल्लक्षणप्रवृत्या आदिवृद्धिः यतः औक्थिक इति शब्दे आदौ एव औ इति वर्णः वर्तते। औक्थिक ततश्च य भत्वात् ककारोत्तरवर्तिनः अकारस्य लोपः औक्थिक्य इति। अतः रूपमत्र सिद्धं भवति औक्तिक्यम् औक्थिक्यम् इति। तदेव प्रथमोदाहरणविषये मूले उक्तं गोत्राणां धर्मां छन्दोगानां धर्माम्नायो वा छान्दोग्यं तदनन्तरम् उक्तं गौक्थिक्यम्। इदानीम् अग्रे याज्ञिक इत्यपि एकः तत्र शब्दः दृश्यते। एवं खलु। तत्र नैव याज्ञिक इति न याज्ञिक्य
याज्ञिक्यम् इति दृश्यमानं वर्तते। तर्हि तत्र कथं विग्रहः इति चेत् याज्ञिकानां धर्मः आम्नायः वा इति विग्रहः भवति। एवं खलु तत्र इत्यस्मिन् अर्थे इत्यस्मिन् विग्रहे अथवा एतादृश अर्थे स्वीकारे याज्ञिक इति शब्दात् षष्ठ्यन्तात् छन्दो गौक्थिक याज्ञिक बहुवचनटान्यः इत्यनेन सूत्रेण तत्र ञ इति प्रत्ययः भवति। एवं खलु तर्हि याज्ञिक य पर्जन्यविलक्षणप्रत्यय आदिवृद्धिः याज्ञिक य भत्वात् अलोपः याज्ञिक य याज्ञिक्य सु अं पूर्वरूपं च विधाय याज्ञिक्यम् इति रूपं तत्र भवति सिद्धम्। अग्रिमं शब्दं वयं पश्यामः चेत् सूत्रे वर्तते तद् बाह्वृच्यम् इति। बाह्वृच्यम् इति तु उदाहरणं साधनीयं। मूले किमुक्तं बहुवृचन नैव बहुवृच इति शब्दः एवं खलु मूले उक्तः बाह्वृच्यं। तर्हि कथं विग्रहः अस्य इति चेत् बह्वृचानां धर्मः आम्नायः वा इति वा तत्र विग्रहः द्रष्टव्यः। तर्हि अत्र मूलशब्दः कः इति चेत् बह्वृचानां धर्मः आम्नायः वा इत्यस्मिन् अर्थे बह्वृच इति शब्दादेव। एवं किल छन्दो गौक्ति याज्ञिक बहुवृचनटान्यः इत्यनेन सूत्रेण ञ इति प्रत्ययो भवति। बह्वृच ञ आदिवृद्धिः बाह्वृच् य बाह्वृच्य ततः सुप्रत्ययः सस्यऋत्वे सोः स्थाने अं पूर्वरूपादिकं विधाय बाह्वृच्यम् इत्यपि रूपम् अत्र सिद्धं भवति। अन्यद् रूपं वर्तते नाट्यं। कथं सिद्ध्यति नाट्यं चेत् तदेव तद् अत्र सूक्ष्मैषिकया ज्ञेयं। नाम रूपसिद्धिः सूक्ष्मैषिका नाम यथा पूर्वं रूपसिद्धिः कृता तद्वद् अत्रापि इति। तर्हि नाट्यं तत्र नटानां धर्मः आम्नायः वा इति अर्थः करिष्यते। तर्हि तत्र नट आम् इति षष्ठ्यन्तात् तदेव छन्दो गौक्थिक याज्ञिक बहुवृचनटान्यः इत्यनेन सूत्रेण ञ इति प्रत्ययः तस्य य इति अवशिष्यते। न य नित्वात् तत्र आदिवृद्धिः नाट य यस्य चैतन्येन भत्वात् अलोपः नाट् य नाट्य सुप्रत्ययः अं पूर्वरूपादिकं च विधाय नाट्यम् इति रूपं सिद्धं भवति। सम्यक्। तर्हि इदानीं व्याख्यातारम् अनुसरामः। व्याख्याता किं कथयति तत् पश्यामः। कथयति ननु नटस्य अचरणत्वात् तत्र धर्माम्नाययोः कथम् अन्वयः इत्याशङ्कते इति। एवं खलु एवं किल नाम नटशब्दः तु चरणवाचकः नास्ति खलु। तर्हि धर्माम्नाययोः तस्य अन्वयः कथं तस्य सम्बन्धः अन्वयो नाम सम्बन्धः कथम् इत्याशङ्कते। नाम एतादृशीं शङ्कां पुरस्कृत्य वदति। तस्याः शङ्कायाः समाधानं तु वयम् अग्रिमे पाठे करिष्यामः। अद्यतनपाठे तावत् अत्रैव इदमेव पठामः। अत्रैव मङ्गलं क्रियते मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च अस्माकं क्रमे तद्धितेषु शैषिकप्रकरणस्यास्य
सप्तत्रिंशः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।